छात्राः स्वागतम्। अद्य वयं विसर्गसन्धेः लोपरूपाणि पठामः। अद्य विसर्गसन्धेः द्वितीयः इति मया किमर्थं लिखितं, यतः पूर्वस्यां कक्षायाम् अस्माभिः विसर्गस्य ओत्वं दृष्टम् अस्ति। In the last class we have seen the visarga has becoming O. Today we will see the elimination of the visarga, where visarga is eliminated. There are two ways of this. Prathamah asti visargasya otvam. Visargat यदि पूर्वम आवर्णः भवति तदानीं विसर्गस्य लोपः भवति. Before visarga, if it is a then it becomes lopa. उदाहरणं पश्यामः. बालाः अधिकं गच्छन्ति. बालाः अधिकं गच्छन्ति. अत्र विसर्गः अस्ति. विसर्गात् पूर्वम् आवर्णः अस्ति. तस्मात् किं भवति? एतत् किं भवति? बाला गच्छन्ति. अत्र विसर्गस्य लोपः. वयम् उदाहरणं दृष्टवन्तः यत् गुणाः अधिकं गुणाः गुणज्ञेषु क्षम्यताम् गुणा गुणज्ञेषु गुणा भवन्ति. किं भवन्ति? अत्र पश्यन्तु, विसर्गस्य लोपः जातः. अत्र सर्वत्र विसर्गस्य लोपः जातः. अवगतं? बालाः विसर्गात् पूर्वम् गुणाः विसर्गात् पूर्वम् अस्ति. गुणाः विसर्गात् पूर्वम् अस्ति. अत्र सर्वत्र किम् अभवत्? विसर्गस्य लोपः. यदि अभवति बालः गच्छति, बालो गच्छति, गुणः गुणज्ञेषु गुणो गुणज्ञेषु गुणः भवति, गुणो भवति इति भवति. परन्तु यदा आवर्णः आयोज्यते, आवर्णे सति विसर्गस्य लोपः सम्भवति इति एकं नियमः. द्वितीयं नियमं पश्यामः. एतत् स्पष्टमस्ति इति भावयामि. विसर्गात् पूर्वम्. इदानीं द्वितीयं नियमं पश्यामः. यदि विसर्गात् परं अवर्णात् भिन्नस्वरः. विसर्गात् अनन्तरं अवर्णात् भिन्नस्वरः. अवर्णात् भिन्नः स्वरः नाम किम्? आ
इ उ इत्यादीनि भवन्ति। यथा अहम् अत्र लिखामि आ इ नाम इ इत्यपि भवति, उ उ रु इत्यादिकम् इत्यादि स्वराः अवर्णात् भिन्नाः स्वराः यदा भवन्ति तदानीमपि विसर्गस्य किं सम्पाद्यते, लोपः। तदानीमपि विसर्गस्य लोपः सम्पाद्यते। पश्यामः यथा इति। उदाहरणम् अत्र लिखामि, बालः इति लिखामि वा? अस्तु, बालः इत्यादीनि लिखामः। यथा आ इ अनन्तरम् उ ए। अत्र पश्यन्तु, बालः आगच्छति, बालः आगच्छति, बाल आगच्छति, बालः इच्छति, बाल इच्छति, बालः बालः उपविशति, बाल उपविशति, एधते, बालः एधते, बाल एधते। पुनरेकवारं पश्यामः, स्पष्टतया शृण्वन्तु भवन्तः। विसर्गस्य लोपः द्विधा सम्भाव्यते। यदा विसर्गात् पूर्वम् आवर्णः अस्ति तदानीं लोपः भवति। यथा बालाः गच्छन्ति, बाला गच्छन्ति, गुणाः गुणज्ञेषु, गुणा गुणज्ञेषु, गुणाः भवन्ति, गुणा भवन्ति इति भवन्तः जानन्ति। विसर्गात् अनन्तरम् अवर्णात् भिन्नस्वरः अदर देन आ, अर्थात अवर्णात् भिन्नाः स्वराः के आ इ उ रु ए ऐ ओ औ। यदा एते स्वराः भवन्ति तदानीमपि विसर्गस्य लोपः सम्भव्यते। बालः आगच्छति, बाल आगच्छति, बालः इच्छति, बाल इच्छति, बालः उपविशति, बाल उपविशति, बालः एधते, बाल एधते। अत्र सर्वत्र विसर्गस्य लोपः जातः। My dear students, elimination of the visarga is done in the two types. There are two types to eliminate the visarga. One is before the visarga. If you find the swara a, then visarga will be lopa. For example, balaha gacchanti, bala gacchanti. Though the visarga is eliminated here. Gunaha gunagneshu, there because a is there, so the visarga is eliminated here also. Gunaha bhavanti, here also because before the visarga a is there, the visarga is eliminated. Next, there is one more formula that after the visarga, other than a, that means a, e, u, r, e, I, o, au, any swara is there, then this visarga will be eliminated. This is very important. In the exam it may come. Balaha agacchati, bala agacchati, balaha ichchati, bala ichchati, balaha upavishati, bala upavishati, balaha edhate, bala edhate. Because here
Visarga is eliminated because A, E, U and A. Here Visarga is eliminated because of the A. Everywhere A is there. I hope it is very clear. Please note down the examples, and many examples you will get in the further lessons. We will see in the next lessons. गुणागुणज्ञेषु गुणा भवन्ति ते निर्गुणं प्राप्य भवन्ति दोषाः सुस्वादुतोयाः प्रभवन्ति नद्यः समुद्रमासाद्य भवन्त्यपेयाः इति विसर्गसन्धेः उदाहरणस्य श्लोकः अस्ति। अष्टमकक्षायां नवमकक्षायां च एषः श्लोकः अस्ति। बहूनि एतादृशानि उदाहरणानि सन्ति। सिंहः गर्जति इति सिंहो गर्जति इति भवति। यदि सिंहाः गर्जन्ति इति भवति तदानीं सिंहा गर्जन्ति। मयूरः नृत्यति, मयूरः नृत्यति, मयूरो नृत्यति. You should be remembering this very well. Why? Because know the difference between these two. Simhah garjati. Here what is there? Here A is there. Here only A and Visarga is there. That's why it will become O. So it becomes Simho Garjati. Same Simhaha Garjanti. Here what is this? A and Visarga. So that's why it will become Simha Garjanti. Are you getting the point? Here the Visarga is eliminated. Mayuraha nrityati. Because of this Mayuro nrityati. Mayuraha विसर्गस्य लोपः. यदा विसर्गात् पूर्वम् अवर्णः अस्ति तदानीम् ओ भवति. यथा सिंहः अधिकं गर्जति, सिंहो गर्जति. यदि विसर्गात् पूर्वम् आवर्णः अस्ति तदानीं विसर्गस्य लोपः भवति. सिंहा गर्जन्ति. मयूरः नृत्यति, मयूरो नृत्यति. ओ यदि मयूराः इति विसर्गः भवति तदानीं लोपः भवति. मयूराः नृत्यन्ति इति भवति. स्पष्टम् इति चिन्तयामि. तदग्रे विसर्गस्य अन्यानि अपि उदाहरणानि पश्यामः. अग्रिमकक्षायां विसर्गस्य अन्यत् विकारञ्च पश्यामः. धन्यवादाः.